श्रीशिवमहिम्नः स्तोत्रम् पुष्पदन्तवाचः महिम्नः पारं ते परमविदुषो याद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्तवै गिरः अथावाच सर्वाः स्वमतिपरिणामावधिगृह्णन् ममाप्येषा स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानं तव च महिमा वाङ्मनसयो रतद्व्याहृत्यायं चकितमविदत्ते श्रुतिरपि न कस्य स्तोतव्यः कितिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीतः वाचः परममृतं निर्मितवत स्तव ब्रह्मण किं भागापि सुरगुरुर्विस्मयपदम् मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमतनबुद्धिर्व्यवसिता तवैश्वर्यं यत् जगदुदयरक्षा प्रलयकृत् त्रयीवस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु त्रयीवस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु अभाव्यानामस्मिन् वरदरमणीयामरमणिं विहन्तुं व्याक्रोशिं विदधत इहैके जडधियः किमिह किं कायः स खलु किमुपाय स्त्रीभुवनं किमाधारो दाता सृजति किमुपादान इति च अतर्क्यैश्वर्ये त्वया न वसरदुस्तो हतधियः कुतर्कोऽयं काश्चिन्मुखरयति मोहाय जगतः अजन्मानो लोका किमभयवन्तोऽपि जगता मधिष्ठातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्याद् भुवनजननी कः परिकरो यतो मन्दास्त्वां प्रत्यमरभरसंसेरत इमे त्रयी साङ्ख्यं योगः पशुमत् पतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्याद्रिजुकुटिलनाना पथजुषां नृणामेको गम्यस्त्वमसि पयसा मर्णव इव महोक्षः खट्वाङ्गं परशुरजिनं भस्मफणिनः कपालं चेति यत्तव वरदतन्त्रोपकरणं सुरास्तां तं वृद्धिं ददति च भवदभ्रूप्रणिहितां न हि आत्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं किश्चित् सर्वं सकलमपरस्तव ध्रुवमिदं परो द्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव
स्तुवञ्जीहि त्वां न खलु ननु दृष्टा मुखरता तवैश्वर्यं यत्नाद् यदुपरि विरिञ्चो हरिरध परीक्षितुं यातावन्लमन लस्कन्दवपुषः ततो भक्तिश्रद्धा वरगुरुगृणदाभ्यां गिरिशयत् स्वयं तस्थिताभ्यां तव कृमणुवृत्तिर्न फलति अयत्नादापाद्य त्रिभुवनमवैरभ्यतिकरं दशास्यो यद्बाहुं परवशान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्ते स्त्रीपुरहरविस्फुरजितमिदम् अमुष्या त्वत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवासतो विक्रमयतः अलाभ्यापातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वयासीद् ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्राम्णो वरद परमोच्चैरपि सति मदश्चक्रे बाणः परिजनविधेयास्त्रिभुवनः न चित्रं तस्मिन् वरिवसितरि त्वच्चरणयोर्न कस्याप्युन्नत्यै भवति शिरसस्त्वयवनतिः अकाण्डः ब्रह्माण्डाक्षय चकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयनविषं संहृतवतः न सकल्मासः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असीद्यार्थः नैव क्वचिदपि सदेवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखः न सपश्यन्निशा त्वमितरसुरसाधारणं स्मरः स्मरतव्यात्मा नैव शिशुपत्यपरिभवः महीपादाघाताद् व्रजति सहसा पदं विष्णुर्भ्राम्याद्भुजपरिगरुग्णः ग्रहणगणं मुहुर्द्यौर्दौस्त्यं यात्यनिभृत जटाताडिततटा जगद्रक्षायै त्वं नटसि ननु मामैव विभूता व्यापी तारागणगुणितफेनोद्गमरुचिः प्रवाहो वारां यः पृषत्तलधूदृष्टशिरसि ते जगद्द्वीपाकारं जलधिवलयं तेन कृतमी त्यनेनैवोन्नेयं धृतमहिं दिव्यं तव वपुः रतः क्षोणीयन्ता सतद्धृतिरगेन्द्रो धनुरथो रथाङ्गे चन्दार्को रथचरणपाणिः सर इति
दिधक्षोस्ते कोऽयं त्रिपुरतृणाडम्बरविधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रबुधियः हरिस्ते साहस्रं कमलबलिमादाय पदयोर्यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलम् गतो भक्त्युद्रेकः परिणतिमसौ चक्रवपुषः त्रयाणां रक्षायै त्रिपुरहर जागर्ति जगताम् क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमतां क्व कर्म प्रध्वस्तं फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान् प्रतिभुवम् श्रुतौ श्रद्धां बदद्वा दृढपरिकरः कर्मसु जनः क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृतः मृषाणामार्त्वज्यं शरणदशदस्याः सुरगणः क्रतुव्रेसस्त्वत्तः क्रतुफलविदान् व्यसनिनो ध्रुवं कर्तुः श्रद्धा विदुरमविचाराय हिमखः प्रजानाथं मुनाथ प्रसवमभिकं स्वां दुहितरं गतं रोहिद्भूतां रीरमयि मृस्यस्य वपुषा धनुष्पाणिर्यातं दिवमपि सपत्राकृतममुं त्रसन्तं तेद्यापि त्यजति न मृगव्याधरवसः स्वलावण्याशं साधृतधनुषा महनाय तृणवत् पुरः प्लुष्टं दृष्ट्वा पुरमथनपुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटना दवैति त्वामद्दावत वरदमुग्धा युवतयः श्मशाने स्वाक्रीडा स्मरहरपिशाचाः सहचरा चितावस्मालेपास्त्रगपि नृकरोटिपरिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलं तथापि स्मर्तॄणां वरद परममङ्गलमसि मनः प्रत्यक्षिते सविधमवधायातमरुतः प्रहीर्ष्यद्रोमाणः प्रमद सलीलोत्सङ्गीदृशः यदा लोक्याह्लादं हृद इव निमज्यामृतये दधात्यन्तस्तत्त्वं किमपि यमीनस्तन् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवः स्तवामापस्त्वं व्योमतमुधरणिरात्मा त्वमिति च परिच्छन्नामेवं त्वयि परिणता बिभ्रमुतु गिरं
न विद्मस्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं तिस्रो वृत्तिस्त्रिभुवन मथो त्रीनपि सुराः नकारादिर्वर्णैस्त्रिभिरविदधत्तातीर्णविकृति तुर्यं ते धामा वरुन्धानं ऋणुभिः समस्तं व्यस्तं त्वां शरणद गृह्णात्योमिति पदं भवः सर्वो रुद्रः पशुपतिरथोग्रः सहमहं तथा भीमेशानाविति यदभिधानाष्टकमिदम् अमुस्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रविहितनमस्योऽस्मि भवते नमो नेदिष्ठाय प्रियदवदभीष्टाय च नमः क्षोधिष्ठाय स्मरहर महिष्ठाय च नमो वर्षिष्ठाय त्रिनयनयविष्टाय च नमः सर्वस्मै ते तदिदमिति सर्वायै च नमः बहुलरजसे विश्वोत्पाद्यो भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्तोद्रिक्तो मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेदं क्व च तव गुणशीलो सीमोल्लङ्घिनिसा स्वधृतिः इति चकितममन्दीकृत्य ममा भक्तिराधाद् वरदचरणयोस्ते वाक्यपुष्पोपहारम् हसितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखालेखनी पुत्रमुर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीशपारं न याति असुरसुरमुनीन्द्रैरचिततस्येन्दुमौलेर्ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगुणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलुधुवृत्तैः स्तोत्रमेतच्चकार अहर नवाद्यं दुर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान् यः स भवत् शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिर्मांश्चः महेशा न परो देवो महिम्ना न परा स्तुतिः अघोरा न परो मन्त्रो नास्ति तत्त्वं गुरुः परम दीक्षादानं तपस्तीर्थं ज्ञानं यागादिका क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति खोडसिं
कुसुमदशनामा सर्वगन्धर्वराजः शिशुशशिधरमौलिर्देवदेवस्य दासः स खलु निजमहिम्नो भ्रष्ट एवास्य रोषात् स्तवनमिदमकारसीददिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदममोघं पुष्पदन्तप्रणीतम् आसमाप्तमिदं स्तोत्रं पुण्यगन्धर्वभासितम् अनौपम्यं मनोहारि शिवमीश्वरवर्णम् इत्येषा वाङ्गमयी पूजा श्रीमच्छङ्करपादयो अर्पिता तेन देवेश प्रियतां मे सदा शिवः तव तत्त्वं न जानामि कीदृशोऽसि महेश्वरः यादृशोऽसि महादेव तादृशाय नमो नमः एककालं द्विकालं वा त्रिकालं यः पठे नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रे किलिविषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणीतो भवति भूतपतिर्महेशः सुप्रीणीतो भवति भूतपतिर्महेशः। ओम नमः शिवाय ओम नमः शिवाय ओम रुद्राय नमः ओम श्री रुद्राय नमः ओम श्री रुद्राय नमः ओम श्री रुद्राय नमः ओम श्री शिवाय नमस्तुभ्यं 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 शिवाय नमस्तु।